न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकसीः शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वधन्वानि तन्मसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि ललाटाय नमः। हगुंसस्सुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिर्दुरोणसत् नृषद्वरसद्धृतसद्व्योमसद् अब्जागोजारतजा अद्रिजारतं बृहत् भ्रुवोर्मज्जाय नमः। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृच्छोर्मृक्षीयमामृतात् नेत्राभ्यान्नमः। नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च कर्णाभ्यान्नमः। मानस्थोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषग वीरान्मानो रुद्रभामितो वधिर्हविष्मन्तो नमसा विधेमते। नासिकायै नमः। अवतत्यधनुस्त्वगुं सहस्राक्षशतेषु धे निशीर्य शल्यानां मुखा शिवो न सुमना भव। मुखाय नमः। नीलग्रीवासितिकण्ठा शर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वधन्वानि तन्मसि कण्ठाय नमः। नीलग्रीवासितिकण्ठादिवगुं रुद्रावुपश्रिताः तेषागुं सहस्रयोजने वधन्वानि तन्मसि उपकण्ठाय नमः। नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यान्नमः। याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मजा परिभुजा उपबाहुभ्या नमः। परिणो रुद्रस्य हेतिर्वृणक्तु परि त्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुष्वमीढ्व स्तोकायतनयाय मृडया मणिबन्धाभ्यान्नमः। एतीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः तेषागुं सहस्रयोजने वधन्वानि तन्मसि
हस्ताभ्यां नमः सद्यो जातं प्रपज्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनीभ्यां नमः अघोरेभ्यो धघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् अनामिकाभ्यां नमः ईशान सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः पार्श्वाभ्यां नमः विज्जं धनुः कपर्दिनो विशल्यो बाणवागुम्भुत अनेशन्नश्चेशव आभुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मीडुष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागही कट्यै नमः ये भूतानामधिपतयो विशिखासः कपर्दिनः तेषागुं सहस्रयो जने वधन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विविज्झन्ति पात्रेषु पिबतो जनान् तेषागुं सहस्रयो जने वधन्वानि तन्मसि अण्डाभ्यां नमः सशिरा जातवेदाः अक्षतं परमं पदं
वेदानागुं शिरमुत्तमम् जातवेदसे शिरसि माता ब्रह्मभूर्भुवः सुवरोम् अपानाय नमः मानो मखान्तमुतमानो अर्भकम् मानवुक्षन्तमुतमानवुक्षितम् मानो वधिपितरम् मोतमातरम् प्रियामान स्तनुवो रुद्ररीरिषः ऊरोऽभ्यान्नमः येषते रुद्रभागस्त्वञ्जुषस्व तेनावसेन परो मूजवतीतो ह्यवततधन्वा पिनाकघस्तः कृत्तिवासाः जानुभ्यान्नमः सगुं सृष्टजित्सोमपाबाहुषर्जूर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहमित्रागुम् अपबाधमानः जङ्गाभ्यान्नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोऽह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्भाभ्यान्नमः ये पथां पथिरक्षय ऐल मृदाय व्युधः तेषागुं सहस्रयोजने बधन्वानि तन्मसि पादाभ्यान्नमः अध्यवोचदधिभक्ता प्रथमो दैव्यो भिषक् अहीगुं च सर्वाञ्जं भजन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः तृतीयनेत्राय नमः प्रमुञ्च धन्वनस्त्वमुभजोरार्तिजोर्जाम् याश्च ते हस्तयिषभः पराता भगवो वपा अस्त्राय फट् यजेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयो जने वधन्वानि तन्मसि इति दिग्बन्धः इति प्रथमोऽन्यासः।